नमामि ते देवपदारविन्दं प्रपन्नतापोपशमातपत्रम्। यन्मूलकेतायदयोञ्जसोरु संसारदुःखं बहिरुक्षिपन्ति। धातर्यदस्मिन् भव ईश जीवास्तापत्रयेनोपहता न शर्म। आत्मल्लभन्ते भगवंस्तवाङ्घ्रिछायां स विद्यामत आश्रयेम। मार्गन्ति यत्ते मुखपद्मनीडैश्छन्दःसुपर्णैर्ऋषयो विविक्ते। यस्याघमर्षो दशरिद्वरायाः पदं पदं तीर्थपदः प्रपन्नाः। यच्छ्रद्धया श्रुतवत्या च भक्त्या संसृज्यमाने हृदये वधाय। ज्ञानेन वैराग्यबलेन धीरा।